येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिये नमः। श्रोत्रारन्ते च नैर्गुण्यैर्महर्षिभिर्दिवं तुष्टूयमानोऽप्यगुणो विभुर्विजेतेतराम्। गतकक्षायां कृदन्तप्रकरणे अस्माभिः पूञो निवासे इति वार्तिकपर्यन्तं दृष्टमस्ति। अत्र कक्षायाम् इदानीं वयं सिनोतेर्ग्रासकर्मकर्तृकस्य इति वार्तिकात् पठामः। सिनोतेः ग्रासकर्मकर्तृकस्य इति वार्तिकम्। सिनोतेः इत्युक्ते अत्र शी बन्धने इति धातुः विवक्षितः। तस्मात् परस्य निष्ठा तस्य न त्वं विधीयते। कदा? ग्रासकर्मकर्तृकस्य इति। कर्म एव कर्ता कर्मकर्ता, ग्रासः कर्मकर्ता यस्य सः ग्रासकर्मकर्तृकः तस्य ग्रासकर्मकर्तृकस्य इति। इदानीं किमस्ति? शी धात्वादेशस्य सि ता निष्ठा इति सूत्रेण त प्रत्ययः सि ता। इदानीं सिनोतेर्ग्रासकर्मकर्तृकस्य इत्यनेन न त्वं सिनः ग्रासः इति। सिनः ग्रासः। ग्रास इति किं? सिता पाशेन सूकरी। सिता पाशेन सूकरी इत्यत्र शी धातोः त प्रत्ययः यद्यपि कृतः किन्तु अत्र ग्रासः कर्मकर्ता नास्ति इति कृत्वा तकारस्य नकारादेशः नैव भवति। कर्मकर्तृक इति किं? सितः ग्रासः देवदत्तेन। अत्र ग्रासः कर्मकर्ता नास्ति इति कृत्वा अत्रापि तकारस्य नकारादेशः न भवति। अग्रे सूत्रमस्ति ओदितश्च इति। ओदितः च इति पदच्छेदः द्विपदं सूत्रम्। ओदितः इति पंचमी विभक्ति एकवचनं, तस्मात् ओदितः इति च इति अव्ययम्। ओत् इत् यस्य सः ओदित् तस्मात् ओदितः। ओदितः च ओकारेतो धातोः परस्य निष्ठातस्य रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रात् निष्ठातः इति अनुवर्तते, नः इति च अनुवर्तते। निष्ठातस्य न त्वं स्यात् इत्यर्थः। इदानीम् अत्र भुजो इति धातुः। भुजो इत्यत्र ओ जकारोत्तरवर्ती ओकारः यः श्रूयते सः अनुनासिकः, अतः तस्य उपदेशे अजनुनासिक इत्यनेन इत्संज्ञा। ओत् इत् यस्य सः ओदित्, अयं भुज इति धातुः ओदित्। ततः निष्ठा इति सूत्रेण क्त प्रत्ययः भुज क्त अनुबन्धलोपे भुज त इति वर्तते। इदानीम् अयम् ओदित् इति कृत्वा ओदितश्च ओदितः परस्य निष्ठा तस्य न स्यात् इति न त्वं। ततः प्राक् ओदितश्च इति सूत्रं त्रिपाद्यां वर्तते, चोः त्रिपाद्याम् अन्ते वर्तते, चोः कुः इति सूत्रमपि त्रिपाद्यां वर्तते, ततः प्रागस्ति। ओदितश्च इत्यतः प्रागस्ति। अतः त्रिपाद्यां परशास्त्रस्य असिद्धत्वात् पूर्वशास्त्रं चोः कुः इति कुत्वमादौ भवति। कुत्वे भुग् जकारस्य कुत्वं गकारः, भुग् ता भुग् न भुग्न भुग्नः इति। टु ओष्वी गतिवृद्ध्योः इति धातुः। टु ओष्वी इति टु इत्यस्य आदन्निटुडवः इत्यनेन इत्संज्ञा, ओ इति अनुनासिकः उपदेशे अजनुनासिक इत्यनेन इत्संज्ञा, श्वी इति वर्तते। इदानीम् उत् इति उपसर्गपूर्वक श्वी इति धातोः क्ता प्रत्ययः उत् श्वी क्ता। इदानीम् अयम् ओदित् इति कृत्वा ओदितश्च इति सूत्रेण निष्ठातकारस्य नकारः, ततः प्राक् तस्य असिद्धत्वात् छुवोषूडनुनासिकस्य इति एकं सूत्रम् अस्माभिः पूर्वम् अधीतमस्ति। सतुक्कस्य छस्य वस्य च क्रमात् ष ऊठ् एतावादेशौ स्तः क्वौ झलादौ च क्ङिति इत्यर्थकेन छुवोषूडनुनासिके च इति सूत्रेण
ऊठ इति आगमः भवति। श्वी इत्यत्र वकारस्य ऊठ आगमे उत श उ इति जातम्, शु इति जातम्। इदानीं उत् शु ता उत् इति उपसर्गपूर्वक उत् शु ता। इदानीं ओदितश्च इत्यनेन तकारस्य नकारः उत् शु न। इदानीं षष्ठोटि इति शकारस्य छकारः विकल्पेन षष्ठोटि पदान्ताज्झयः परस्य शस्य छो वा स्यात् अटि इति छत्वे उच्छूनः इति रूपं सिद्ध्यति। उच्छूनः। अत्र किञ्चित् वक्तव्यमस्ति। श्वी इति स्थिते अयं यजादिगणे पठितः, अतः यजादित्वात् सम्प्रसारणं भवति। षु उ वकारस्य सम्प्रसारणम् उकारः, मया पूर्वम् उक्तं यत् तन्न। उत् षु उ इ सम्प्रसारणाच्च इत्यनेन पूर्वरूपं षु इति जातम्। इदानीं हलः इति एकं सूत्रमस्ति। हल उत्तरस्य सम्प्रसारणस्य इको दीर्घः स्यात् इति दीर्घः। शू उत् शू न उच्छूनः इति रूपं सिद्ध्यति। श्वीदितो निष्ठायाम् इत्यनेन इडागमः अत्र न भवति। मया पूर्वं छोषुडनुनासिके च इति सूत्रस्य प्रसक्तिः कृता, तदत्र न भवति, सम्प्रसारणं कर्तव्यम्। अग्रे ओहाक् त्यागे, ओहाक् इति अयं धातुः जुहोत्यादिगणे वर्तते। अयमपि ओदित्, हा इति अवशिष्यते। इदानीं हा इति इत्यस्मात् क्त प्रत्ययः घूमास्थागापा जहाति सां हलि इत्यनेन आकारस्य ईकारः ही ता इति जातम्। इदानीं ओदितश्च इत्यनेन तकारस्य नकारः ही न हीन हीन। प्र इति उपसर्गयोगे प्रहीन इति स्थिते कृत्य च हा उपसर्गस्थाननिमित्तात् परस्य कृत उत्तरस्य अच उपसर्गस्थाननिमित्तात् परस्य अच उत्तरस्य कृतस्थस्य नस्य नत्वं स्यात् इति णत्वे प्रहीणः इति रूपं सिद्ध्यति। स्वादयः ओदितः इति पूर्वम् उक्तमस्ति। स्वादयः ओदितः इति। शूं प्राणिप्रसवे इति आरभ्य नवधातवः ये सन्ति ते ओदितः भवन्ति। यद्यपि तत्र ओकारस्य इत्संज्ञान ओकारः तत्र नास्त्येव, किन्तु वार्तिकेन स्वादयः ओदितः इति वार्तिकेन तेषाम् ओदित्वम् अतिदिश्यते। ओदित्वम् ओतित्वम् ओतः इत्वम् अतिदिश्यते। अतः एते नवधातवः ओदितः भवन्ति। तथा चेत् शू धातोः क्त प्रत्यये सूता सूनः इति भवति। सूनः। एवं शुकः किति इति कित्वात् इडागमः न भवति। धूङ् परितापे अस्मात् क्तः ओदित् स्वादयः ओदितः इति उक्तत्वात् नत्वं दूनः सूनः सूनवान् तवतु प्रत्यये दूनः दूनवान्। ओदिन् मध्ये डीङः पाठसामर्थ्यात् नेट्। तेषु नवसु धातुषु मध्ये ओदिन् मध्ये स्वादयः ओदितः इत्यत्र स्वादिषु मध्ये डीङ् धातुः पठितः वर्तते। डीङ् धातोः क्त प्रत्यये डी ता। इदानीं दीनः उड्डीनः इति भवति। इदानीम् अयं डीङ् इति धातुः सेट् डी ता इति स्थिते आर्धधातुकस्य इड्वलादेः इति सूत्रेण इडागमः यद्यपि प्राप्तः, तत्र इडागमे प्राप्ते ओदितत्वात् स्वादयः ओदितः स्वादिमध्ये डीङ् धातोः पाठात् अत्र क्त प्रत्ययोगे इडागमः न भवति इति वक्तव्यम्। इडागमः भवति चेत् निष्ठा प्रत्यय अव्यवहित पूर्वे डीङ् धातुः न भवति। अतः तकारस्य नकारादेशः न स्यात् इटाव्यवधानात्। अतः किं वक्तव्यम्? ओदिन् मध्ये डीङः पाठसामर्थ्यात् अयं
न सेट् उड्डीनः इति। अग्रे सूत्रं द्रवमूर्तिस्पर्शयोः श्यः इति। द्रवमूर्तिस्पर्शयोः श्यः इति पदच्छेदः द्विपदं सूत्रं। द्रवमूर्तिस्पर्शयोः इति सप्तमी विभक्ति द्विवचनं। श्यः इति शेङ्गतौ इति धातोः कृतात्वस्य निर्देशः षष्ठी विभक्ति एकवचनं श्यः इति। द्रवमूर्तिश्च स्पर्शश्च द्रवमूर्तिस्पर्शौ तयोः द्रवमूर्तिस्पर्शयोः इति इतरेतरयोगद्वन्द्वात् सप्तमी विभक्ति द्विवचनं। द्रवस्य मूर्तौ मूर्तिः नाम काठिन्यमित्यर्थः। द्रवस्य मूर्तौ काठिन्ये मूर्तौ इत्यस्य काठिन्ये इति स्पर्शे च अर्थे शैङः शङः सम्प्रसारणं पुत्रपुत्रोस्तत्पुरुषे इति सूत्रात् सम्प्रसारणम् इति अनुवर्तते। द्रवस्य मूर्तौ काठिन्ये स्पर्शे च अर्थे शैङः सम्प्रसारणं स्यात्। निष्ठायाम् इति अस्य सूत्रस्य अर्थः। द्रवस्य मूर्तौ काठिन्ये स्पर्शे च अर्थे शैङः सम्प्रसारणं स्यात् निष्ठायाम् इति। इदानीं शैङ्गतौ इति धातोः किं निष्ठा इति सूत्रेण क्ता प्रत्ययः शैङ् क्ता अनुबन्धलोपे शै ता। इदानीम् आदे च उपदेशे अशिति उपदेशे एजन्तस्य धातुः आत्वं स्यात् न तु शिति इति आत्वं श्या त इति अस्ति। श्या त इति स्थिते इदानीं द्रवमूर्तौ काठिन्ये च स्पर्शे शैङः सम्प्रसारणं स्यात् निष्ठायाम् इत्यर्थकेन द्रवमूर्तिस्पर्शयोश्यः इति सूत्रेण सम्प्रसारणं। श्या इत्यत्र यकारस्य सम्प्रसारणम् इग्गणसम्प्रसारणम् इत्यनेन इकारः। शु इ आ सम्प्रसारणाच्च इत्यनेन पूर्वरूपं शि इति जातं शि त। इदानीं हलः इत्यनेन हलः हल उत्तरस्य सम्प्रसारणस्य इको दीर्घः स्यात् इति दीर्घः शी त इति स्थिते इदानीं तकारस्य निष्ठातकारस्य नकारविधायकम् एकं सूत्रम् आह श्यः अस्पर्शे इति। श्वस्पर्शे श्यः अस्पर्शे इति पदच्छेदः द्विपदं सूत्रं। श्यः इति शेङ् धातोः कृतात्वनिर्देशस्य श्यः इति पंचमी विभक्ति एकवचनं। रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रात् निष्ठातः नः इति अनुवर्तते। एवं शैङः निष्ठातस्य नः स्यात् अस्पर्शे अर्थे स्पर्शभिन्ने अर्थे इति। किं जातं शीनं घृतम् इति। अत्र अस्पर्शरूपार्थः वर्तते अतः तकारस्य नकारः शीनं घृतं घनीभूतम् इत्यर्थः। धातूनाम् अनेकार्थत्वात् अग्रे शीनं घृतम् अस्पर्शे किं शीतं जलम्। एतत्तु अस्पर्शेति न उच्यते चेत् श्यः। इदानीं शेङ् धातोः निष्ठा तस्य न स्यात् सर्वेषु अर्थेषु। एवं शीतं जलम् इत्यत्रापि इदानीं शीनं जलम् इति स्यात् तन्मा भवतु इत्येतदर्थम् अस्पर्शे इति उक्तम्। द्रवमूर्तिस्पर्शयोः इति किम्। द्रवमूर्तिस्पर्शयोश्यः इति सूत्रे सम्प्रसारणविधायके सूत्रे द्रवमूर्तिस्पर्शयोः इति किमर्थम् इति प्रश्नः। संश्यानः वृश्चिकः अत्रापि इदानीं किं स्यात् सम्प्रसारणं स्यात् द्रवमूर्तिस्पर्शयोः। अत्र वृश्चिकः यः वर्तते स्पर्शस्य अप्रतीतेः अत्र सम्प्रसारणं न भवति। स्पर्शस्य प्रतीतिः अत्र न भवति वृश्चिकस्य। अतः किं भवति सं श्यैङ सं श्या त इति स्थिते अत्र द्रवमूर्तिस्पर्शयोः नास्ति स्पर्शार्थे नास्ति अतः सम्प्रसारणं न भवति। सम्प्रसारणं न भवति चेदपि श्वस्पर्शे इति सूत्रेण निष्ठातकारस्य नकारादेशस्तु भवत्येव तेन संश्यानः वृश्चिकः। शीतात् संकुचितः इत्यर्थः शीतात् संकुचितः इति। अग्रे
प्रतेश्च इति सूत्रम्। प्रतेः च इति पदच्छेदः द्विपदम् इदं सूत्रम्। प्रति इति शब्दस्य अनुकरणस्य प्रतेः इति षष्ठी विभक्ति एकवचनम्। प्रतेः इति सप्तमी विभक्ति एकवचनम्। सप्तमी न षष्ठी विभक्ति एकवचनम्। प्रतिपूर्वस्य इति। द्रवमूर्तिस्पर्शयोः शः इति सूत्रात् शः इति षष्ठ्यन्तं पदमनुवर्तते। शङः सम्प्रसारणं पुत्रपुत्योस्तत्पुरुषे इति सूत्रात् सम्प्रसारणम् इति अनुवर्तते। एवं प्रतिपूर्वस्य शः शैङ् धातोः सम्प्रसारणं स्यात् निष्ठायाम् इति सूत्रार्थः फलति। प्रति इति उपसर्गपूर्वक शैङ् धातोः निष्ठा इति सूत्रेण क्ता प्रत्ययः। प्रति शैङ् क्ता अनुबन्धलोपे ता आदेशोपदेशे इति आत्वं प्रति श्या ता इति अस्ति। इदानीं प्रतिपूर्वस्य प्रतिश्या इत्यस्य इत्यत्र प्रतिपूर्वपदमस्ति। ततः शैङ् धातुः अस्ति। तस्य सम्प्रसारणं यकारस्य इकारः हलः इति दीर्घः प्रतिशी ता इति अस्ति। इदानीं प्रतिशी ता इति स्थिते श्वस्पर्शे इत्यनेन नत्वं विधीयते। प्रतिशी न प्रतिशीनः इति। अग्रे सूत्रं विभाषा अभ्यवपूर्वस्य इति। विभाषा अभि अवपूर्वस्य इति पदच्छेदः द्विपदं सूत्रम्। विभाषा इति प्रथमा विभक्ति एकवचनं विकल्पार्थे वर्तते। अभि अवपूर्वस्य इति षष्ठी विभक्ति बहुवचनम्। अभिश्च अवश्च अभि अवौ पूर्वौ यस्मात् यस्मात् सः अभ्यवपूर्वः। अन्यपदार्थः अनुवृत्तः शैङ् धातुः गृह्यते। अभि अवपूर्वः तस्य अभ्यवपूर्वस्य। अभ्यवपूर्वस्य शङः सम्प्रसारणं पुत्रपुत्यो इति सूत्रात् सम्प्रसारणम् इति अनुवर्तते। निष्ठायाम् इति अनुवर्तते। श्यः सम्प्रसारणं वा स्यात् निष्ठायाम्। श्यः शैङ् धातोः सम्प्रसारणं विकल्पेन भवति निष्ठायाम् अभि अवपूर्वस्य। अभ्यवपूर्वस्य शैङ् धातोः इति। अभिश्यानं घृतम्। अभि इति उपसर्गपूर्वक शैङ् धातोः क्ता प्रत्ययः। अभि शैङ् ता आदेशोपदेशे इति आत्वम् अभिश्याता। इदानीं विकल्पेन सम्प्रसारणं। सम्प्रसारणं न भवति इति पक्षे अभिश्याता। इदानीं श्वस्पर्शे इत्यनेन निष्ठातकारस्य नत्वम्। अभिश्यान अभिश्यानं घृतम्। अभिशीनं घृतम्। अभि इति उपसर्गपूर्वक शैङ् धातोः क्ता प्रत्ययः। अभि सम्प्रसारणम् अभ्यवपूर्वस्य इत्यनेन अभि शु इ आ सम्प्रसारणाच्च पूर्वरूपम् अभिषि हलः इति हल उत्तरस्य सम्प्रसारणस्य इको दीर्घः स्यात्। अभिषीता अभिषि न श्वस्पर्शे इत्यनेन त्वम् अभिशीनम् इति। अवश्यानः अवशीनः वृश्चिकः। एवमेव अवपूर्वस्य अवश्यानः अवशीनः वृश्चिकः। व्यवस्थितविभाषेयं कस्मिंश्चिदंशे भवति इति अंशे एव प्रवर्तते। कुत्रचित् न भवति इति अंशे एव प्रवर्तते इति एवं व्यवस्थया यत्र विभाषा उक्ता वर्तते सा विभाषा व्यवस्थितविभाषा इति कथ्यते। देवत्रातो गलग्राहः इति योगे च सद्विधिः इत्यादि उक्तमस्ति। व्यवस्थितविभाषेयं तेन इह न समवश्यानः। समवश्यानः यद्यपि अव इति उपसर्गः अत्र वर्तते तथापि नित्यमेव शैङः सम्प्रसारणं भवति। सम् इति उपसर्गोऽपि तत्र वर्तते। अतः समवश्यानः समवशीनः इति न भवति। अग्रे अञ्चोनपादाने इति सूत्रम्। अञ्चः अनपादाने इति पदच्छेदः द्विपदम् इदं सूत्रम्।
अंचु गतिपूजनयोः इति धातुः अत्र अंचु इत्यनेन गृह्यते। अंचः इति पंचमी विभक्ति एकवचनम्, अनपादाने इति सप्तमी विभक्ति एकवचनम्, न अपादानम् अनपादानं तस्मिन् अनपादाने। रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रात् निष्ठातो नः इति अनुवर्तते। एवञ्च अस्य सूत्रस्य अर्थः अंचः निष्ठातस्य नः स्यात् न तु अपादाने इति। अंच धातोः परे यः निष्ठा तकारः वर्तते तस्य तकारस्य नकारः आदेशः विधीयते। अपादानरूपं तत्र अपादानार्थः अस्ति चेत् न भवति। समक्नः इति रूपं साधनीयमस्ति। समिति उपसर्गपूर्वक अंचु गतिपूजनयोः इति धातोः निष्ठा इति सूत्रेण क्ता प्रत्ययः सम् अंच क्ता अनुबन्धलोपे सम् अंच ता इति अस्ति। इदानीम् अयं ता प्रत्ययः कित्, अतः अनिदितां हलोपधायाः क्ङिति, हलन्तानाम् अनिदितानाम् अङ्गानाम् उपधायाः नस्य लोपः स्यात् क्ङिति इति च प्रत्यये परे, अतः अंच इति नकारस्य लोपः सम् अच् ता इति वर्तते। अयम् अंच इति धातुः सेट्, अतः आर्धधातुकस्य इड्वलादेः इत्यनेन इडागमः अत्र प्राप्तः। इडागमे प्राप्ते अत्र एकं सूत्रमस्ति यस्य विभाषा इति। निष्ठा प्रत्यय विषये विशिष्टम् इदं सूत्रम्, अस्य स्थानम्, अस्य सूत्रस्य स्थानं बहु विशिष्टं वर्तते। एतत् सूत्रं सम्यक् अवगन्तव्यं। यस्य विभाषा इति सूत्रं, यस्य विभाषा द्विपदं सूत्रं। यस्य इति यत् इति शब्दस्य षष्ठी विभक्ति एकवचनं, विभाषा इति विकल्पार्थकं पदं ज्ञायते सुलभमस्ति। यस्य क्वचित् विभाषया इड् विहितः, श्वीदितो निष्ठायाम् इति सूत्रात् निष्ठायाम् इति अनुवर्तते। नेट् वशीकृति इति सूत्रात् नेट् इति अनुवर्तते। यस्य क्वचित् विभाषया इड्विहितः ततः निष्ठायाः इण् स्यात्। यः धातुः सर्वदा सेट् वर्तते तथापि कुत्रचित् इडागमः समग्र संस्कृतवाङ्मये कस्यचित् धातोः कुत्रचित् विकल्पेन अन्यस्मिन् प्रत्यये इडागमः विकल्पेन विहितश्चेत् तस्य धातोः, सः सेट् चेदपि तस्य धातोः निष्ठा प्रत्यय विषये अनिट् भवति सः धातुः इति अस्य सूत्रस्य अर्थः। तर्हि इदानीं सम् अच् ता इत्यवस्थायां अंच धातुः सर्वदा सेट् एव वर्तते। कुत्र विकल्पेन इडागमः विहितः इति चेत् उदितो वा इति एकं सूत्रमस्ति। त्वा प्रत्यये उदितः धातोः विकल्पेन इडागमः विहितः त्वा प्रत्ययस्य। अंचु गतिपूजनयोः इति अयम् उदित्, अतः उदितो वा इत्यनेन त्वा प्रत्यययोगे विकल्पेन इडागमः, अतः अंच धातोः निष्ठा प्रत्यययोगे इडागमः निषिध्यते इति। यस्य क्वचित् विभाषया इड्विहितः अंच धातोः त्वा प्रत्यय विषये उदितो वा इत्यनेन विकल्पेन इडागमः विहितः ततः निष्ठायाः सम् अच् त इत्यवस्थायां निष्ठायाः इडागमः न भवति। उदितो वा इति त्वायां वेट्कत्वात् इह नेट् सम् अच् ता। इदानीं अंचोनपादाने अपादान भिन्न अर्थः अत्र वर्तते, अतः निष्ठातकारस्य नकारः आदेशः भवति। तस्य असिद्धत्वात् अंचोनपादान इत्यस्य असिद्धत्वात् आदौ चोः कुः इत्यनेन कुत्वं भवति। सम् अक् ता। इदानीम् अंचोनपादान इत्यनेन तकारस्य नकारः समक्ना समक्नः। अपादाने किम्? अंचोनपादाने इति सूत्रे अनपादाने इति नोच्यते चेत् अंचः इति सूत्रम्। इदानीम् अपादाने रूपे अर्थेपि निष्ठातकारस्य नकारः आदेशः स्यात्, तन्मा भवतु इत्येतदर्थम् अनपादाने इति उक्तम्। अनपादाने इति उक्तत्वात् उदक्तम् उदकं कूपात्,
कूपात् इति पंचमे रूपार्थः वर्तते, अपादानरूपार्थः वर्तते। अतः उदक्तम्, उदकं कूपात्, उदक्तम् इति उदिति उपसर्गपूर्वकाञ्च धातोः क्त प्रत्यये तकारस्य निष्ठानकारः न भवति। उदक्तम् उदकं कूपात्। इदानीं व्रक्णः इति रूपं साधनीयं। व्रक्णः ओ वृश्चूच्छेदने इति धातुः वर्तते। ओ वृश्चूच्छेदने, व्रश्च इत्यस्मात् क्ता प्रत्ययः, व्रश्च क्ता अनुबन्धलोपे व्रश्च ता इति अस्ति। इदानीम् अयम् ओदित, अतः ओदितश्च इत्यनेन निष्ठातकारस्य, ओदितः धातोः परे विद्यमानस्य निष्ठातकारस्य नकाररूपादेशः प्राप्तः। नकाररूपादेशस्य असिद्धत्वात् व्रश्च भ्रश्च स्रज म्रज जराज भ्राज छशां शः इत्यनेन आदौ षत्वम् एवं संप्रसारणं, संप्रसारणं ग्रहिज्जावै इत्यनेन, ग्रहिज्जावै व्यधि वष्टि विचति व्रश्चति पृच्छति भृज्यति नाम इति च इत्यनेन संप्रसारणं। वृश्च ता इति अस्ति। नत्वस्य असिद्धत्वात् वृश्च इति षत्वे प्राप्ते षत्वनिषेधः उच्यते। निष्ठादेशः षत्वस्वर प्रत्ययेड्विदिषु सिद्धो वाच्यः। निष्ठादेशः षत्वे कर्तव्ये, व्रश्च इति इत्यत्र चकारस्य षत्वे कर्तव्ये निष्ठादेशः सिद्धो वाच्यः। सिद्धत्वे व्रश्च त इत्येव अस्ति। इदानीं व्रश्च त इति स्थिते जल्परकत्व अभावात् व्रश्च त इत्यस्ति। निष्ठादेशः सिद्धः, नाम तकारस्य ओदितश्च इत्यनेन नकारादेशः भवति। भवति चेत् व्रश्च न इति जातम्। इदानीं व्रश्च न, इदानीं किं, षत्वे कर्तव्ये नत्वस्य असिद्धत्वाभावेन जल्परकत्वाभावात् षत्वं न भवति। व्रश् व्रश् व्रश्च न इति अस्ति। नत्वस्य असिद्धत्वात् स्क्वसंयोगात् ज्वरन्ते च इति सूत्रेण सलोपः व्र वृचु इति जातम्। इदानीं चोः कुः इत्यनेन कुत्वं, व्रक् न व्रक्न व्रक्नं। षत्वे कर्तव्ये एव नकारः सिद्धः, कुत्वे कर्तव्ये तु असिद्धः। स्क्वसंयोगात् ज्वरन्ते च इति सलोपे कर्तव्ये तु नकारः असिद्धः एव, तकारः एव वर्तते तत्र। स्क्वसंयोग इति सूत्रदृष्ट्या तकारः वर्तते, चोः कुः इति सूत्रदृष्ट्या व्रश्च त इत्येव वर्तते। केवलं व्रश्च भ्रश्च सृज इति सूत्रेण व्रश्च इति चकारस्य षत्वे कर्तव्ये नकारः सिद्धः। अस्य सिद्धत्वात् झल्परकत्वाभावात् षत्वं न भवति, किन्तु स्कोसंयोग इति सलोपः, चोः कुः इति कुत्वञ्च भवति। व्रक्णः एवं व्रक्णवान् इति। परिस्कन्धः प्राच्य भरतेषु इति षत्वविधायकम् इदं सूत्रम्। ओ वृश्चूच्छेदने इत्यत्र किञ्चित् वक्तव्यमस्ति। ओ वृश्चूच्छेदने अयम् ऊदित् धातुः, अतः ऊदितो वा इति विकल्पेन कुत्रचित् इडागमः विकल्पेन विधीयते। अत्र अर्धधातुक इति इडागमे प्राप्ते यस्य विभाषा इत्यनेन इडागमः निषिध्यते इति एतत् अवगन्तव्यम्। किं परिस्कन्धः प्राच्य भरतेषु, मूर्धन्यादेश निपात विधायकम् इदं सूत्रम्। किं जातं? परिस्कन्धः प्राच्य भरतेषु, अपदान् परिस्कन्धः प्राच्य भरतेषु इति पदच्छेदः, द्विपदं सूत्रम्। प्राच्य भरते
सप्तमी भरतेषु सप्तमी विभक्ति बहुवचनं, परिस्कन्दः इति प्रथमा विभक्ति एकवचनम्। अपदान्तस्य मूर्धन्यः इति अधिकारे इदं सूत्रं पठितं वर्तते। परिस्कन्दः यद्यपि अत्र परेश्च इति पूर्वसूत्रेण सिद्ध्यति षत्वं, परेः परस्य स्कन्देः सस्य शो वा स्यात् इति। तेन षत्वे विकल्पे प्राप्ते प्राच्य भरतेषु षत्व अभावः निपात्यते इति अस्य सूत्रस्य अर्थः। पूर्वेण मूर्धन्ये प्राप्ते परेश्च इति सूत्रेण तदभावः निपात्यते। परिस्कन्दः इति परिपूर्वात् स्कन्देः निष्ठायाः निष्ठा प्रत्ययः निष्ठा तकारस्य लोपः अ इति वर्तते। किं जातं? परि स्कन्द त अनिदितामिति न लोपः, परि स्कद त तकारस्य निपातनात् लोपः, परि स्कद अ परिस्कदा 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 इति जातम्। इदानीं परिस्कन्दः प्राच्य भरतेषु किञ्चित् मया अन्यथा उक्तं। स्कन्दधातुः परिपूर्वात् स्कन्दधातोः निष्ठा प्रत्ययः परिस्कन्द त इति अस्ति। इदानीं तकार लोपः निपात्यते, अनिदितामिति स्कन्द इति नकार लोपः प्राप्तः, तदभावोऽपि निपात्यते। परिस्कन्द आ परिस्कन्दः प्राच्य भरतेषु इति षत्वं निपात्यते। परिष्कन्दः इति परिष्कन्दः। अग्रे अत्र एवमपि कथयन्ति, मूले अपि अस्ति परिस्कन्दः पचाद्यच् इति। परि इति उपसर्गपूर्वकः स्कन्दधातोः पचाद्यच् परिस्कन्द, इदानीं षत्वं निपात्यते परिष्कन्दः इति। निष्ठातकारस्य लोपः इति यदुक्तं मया तत् काष्काकारस्य आशयः। परिष्कन्दः। प्राच्य इति किं? परिष्कन्दः परिस्कन्दः। प्राच्य भिन्ने भरते भरतदेशे उभयता प्रयुज्यते। परिष्कन्दः परिस्कन्दः इति। परिश्च इति षत्वविकल्पः। स्तन्भेः इति षत्वे प्राप्ते प्रतिस्तब्ध निस्तब्धौ च अत्र षत्वं न स्यात्। प्रतिस्तब्धश्च निस्तब्धश्च प्रतिस्तब्ध निस्तब्धौ च। अत्र प्रतिस्तब्ध इत्यत्र स्तन्भेः इत्यनेन षत्वं प्राप्तम्। एवं निस्तब्ध इत्यत्रापि षत्वे प्राप्ते प्रतिस्तब्ध निस्तब्धौ च अत्र षत्वं न स्यात् इति षत्व अभावः उच्यते। षत्व अभावे प्रतिस्तब्धः निस्तब्धः इति रूपं सिद्ध्यति। अग्रे दिवो विजिगीषायाम् इति सूत्रम्। दिवः अविजिगीषायाम् इति पदच्छेदः। द्विपदं सूत्रम्। दिवः इति पंचमी विभक्ति एकवचनं। दिवधातोः पंचमी विभक्ति एकवचनं दिवः इति अनुकरणम्। अर्धाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रात् निष्ठातः नः इति अनुवर्तते। दिवधातुः बहुषु अर्थेषु वर्तते। यथा दिवु क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मद स्वप्न कान्ति गतिषु इति दशाधिकेषु अर्थेषु अयं धातुः धातुपाठे पठितः। किन्तु इदानीम् अविजिगीषा रूपार्थे दिवधातुः परेयः निष्ठातकारः तस्य नकारः अनेन विधीयते। दिवो निष्ठातस्य नः स्यात् अविजिगीषायाम् इति सूत्रार्थः। यद्यपि दिवधातुः निष्ठा इति सूत्रेण क्ता प्रत्ययः दिवु ता इति अस्ति। एवं स्थिते इदानीं सने मेमाघुरभ लभ क्रमसहारहास्त्यर्थेषु इति एकं सूत्रमस्ति। तेन सूत्रेण विकल्पेन इडागमः विहितः। अतः निष्ठायाम् अयम् अनिट् भवति। यद्यपि दिवधातुः सेट्, अन्यत्र सनेमन्तर्ध इति सूत्रेण
इडागमः विकल्पेन विहितः अतः यस्य विभाषा यस्य क्वचित् विभाषया इड् विहितः ततः निष्ठायाः इण् स्यात् इत्यनेन इडागमः अत्र निषिध्यते निषेधे किं जातं दिव् ता छुवोषूडनुनासिके च इति एकं सूत्रमस्ति सतुकस्य छस्य वस्य च क्रमात् श्यो ऊठ् एतावादेशौ स्तः कौ जलादौ च क्ङिति जलादि कित्तस्ति ता प्रत्ययः अतः वकारस्य ऊठ् इति आगमः दि ऊ इको इणचि जू ता इदानीं दिवो विजिगीषायाम् इत्यनेन नकारः जूनः इति विजिगीषायां तु द्यूतः इत्येव भवति विजिगीषायां तु द्यूतः द्यूतक्रीडा तत् जयप्राप्तुमेव जयितुम् इच्छा एव सा क्रीडा दीव्यते क्रीड्यते दिवो विजिगीषायां दिवो निष्ठा तस्य न स्यात् अविजिगीषायां सनीवन्तर्ध इति वेट्कत्वात् इह नेट् द्यूनः विजिगीषायां किं द्यूतम् इति निर्वाणो वाते इति अग्रे सूत्रम् निर्वाणः अवाते इति पदच्छेदः द्विपदं सूत्रम् अविजिगीषया हि तत्र अक्षाः पात्यन्ते इति गम्यते विजिगीषा इति निर्वाणः अवाते इति पदच्छेदः द्विपदं सूत्रम् अवाते इति छेदः निर्वाणः इत्यत्र नि इति उपसर्गपूर्वात् वा गतिगन्धनयोः इति धातुः अत्र विवक्षितः निर्वाणः इत्यत्र निपूर्वात् वातेः रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रात् निष्ठातः नः इति अनुवर्तते अवाते न वातः अवातः तस्मिन् अवाते इति अवातेः इति छेदः कः अर्थः निपूर्वात् वातेः निष्ठा तस्य नत्वं स्यात् वातश्चेत् कर्ता न इति निर्वाणः अग्निः मुनिर्वा निर् इति उपसर्गपूर्वक वा धातोः ता प्रत्ययः निर्वात इति वर्तते इदानीम् अत्र वातः कर्ता नास्ति वातः नाम वातावरणम् इति उच्यते एन्विनार्मेण्ट् इति तदत्र न अत्र मुनिः अथवा अग्निः विवक्षितः वात भिन्नः कर्ता वर्तते अतः निरिति उपसर्गपूर्वक वादातोः ता प्रत्यये निर्वाणो वाते इत्यनेन निष्ठातकारस्य नकारः निर्वा न निर्वाण नत्वम् अट्कुप्वाङ्गुं व्यवायपि निर्वाणः अट्कुप्वाङ्गुं न रुवर्णान्नस्य णत्वं वाच्यम् इति भवति वा इति निर्वाणः अत्र निर्वाणः अग्निः नष्टः इत्यर्थः निर्वाणः मुनिः इति उपरतः इत्यर्थः गत्यर्थः कर्मकश्लेषशिंस्थासवसजनरूहजिरेतिभ्यः किं गत्यर्थः कर्मकश्लेषशिंस्थासवसजनरूहजिरेतिभ्यश्च इति सूत्रेण कर्तरि अत्र क्ता प्रत्ययः कर्मणि न कर्तरि क्ता प्रत्ययः निर्वात इत्यत्र निर्वाणो दीपः वातेन इत्यत्र तु वातस्य करणत्वेन विवक्षितत्वात् कर्तृत्व अभावात् नत्वं निर्वाह्यम् इति सर्वं तत्र वर्तते रुवर्णान्नस्य णत्वं वाच्यम् इति कुत्रचित् मया दृष्टमासीत् नितरां निर्वाणो वातः इत्यत्र नितरां वातः गतः इत्यर्थः भवतु किं जातं निर्वात रुवर्णान्नस्य णत्वं वाच्यं न भवति अत्र उपसर्गादसमासेपि तदपि न भवति अट्कुप्वाङ्गुं व्यवायेपि
अत्र किञ्चित् सन्देहः वर्तते, दृष्ट्वा कथयामि। अग्रे अवातेति छेदः निपूर्वात् वातेः निष्ठा तस्य नत्वं स्यात् वातश्चेत् कर्ता न। वातः कर्ता न भवति चेत् अन्यः कर्ता भवति चेत् भवति। निर्वाणो अग्निः निर्वाणः मुनिर्वा। वाते तु निर्वातो वातः, निर्वातः वातः। अग्रे शुषः कः इति सूत्रम्। शुषः कः इति पदच्छेदः, द्विपदं सूत्रम्। शुषः इति शुष् इति शब्दस्य धातोः पंचमी विभक्ति एकवचनम्। शुषः परस्य रदाभ्यां निष्ठातु इति सूत्रात् निष्ठातः नः इति अनुवर्तते। शुषः परस्य निष्ठा तस्य न स्यात् इति सूत्रार्थः। शुष् ता शुष् ता। इदानीं शुषः कः इत्यनेन निष्ठातकारस्य क इति आदेशः, स च अनेकाल्त्वात् सर्वादेशः। शुष्का शुष्कः इति। अग्रे पचो वः इति सूत्रम्। पचः दुपचिष्पाके इति धातुः अत्र पचः इत्यनेन गृह्यते। पचः इति पंचमी विभक्ति एकवचनं, वः इति प्रथमा विभक्ति एकवचनं विधीयमानं। यथा शुषः कः इत्यत्र शुषः इति पंचमी विभक्ति एकवचनं, कः इति प्रथमा विभक्ति एकवचनं विधीयमानं, तथा रदाभ्यां निष्ठातु इति सूत्रात् निष्ठातः नः इति अनुवर्तते। पच धातोः निष्ठा तस्य न स्यात्। पच ता पच ता। इदानीं चोः कुः इति कुत्वं प्राप्नोति, पचो वः इत्यनेन वत्वं प्राप्नोति। वत्वस्य असिद्धत्वात् चोः कुः इति कुत्वमादौ पक् ता। इदानीं तकारस्य वकारः पक्वः। अग्रे क्षायोमः। क्षायोमः इति क्षै क्षये इति धातुः। क्षै क्षायः इति पंचमी विभक्ति एकवचनं, मः इति प्रथमा विभक्ति एकवचनं विधीयमानं। क्षै क्षये इत्यस्मात् धातोः परे विद्यमानस्य निष्ठा तस्य न स्यात् इति सूत्रार्थः। रदाभ्याम् इति सूत्रात् निष्ठातः नः इति अनुवर्तते। एवञ्च क्षै ता अदे च उपदेशे अशितिक्षा ता क्षाम क्षामः इति। अत्र स्थगयामः। श्रोत्रारन्ते च नैर्गुण्यैर्महर्षिभिरहद्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजेते तराम्।